परिवर्तनापेक्षी जीवनम्। विद्यानगरे सोमः नाम वणिक् आसीत्। प्रौढावस्थायाः प्राप्तितः पूर्वमेव तस्य मातापितरौ नौकायाः अपघाते दिवङ्गतौ आस्ताम्। अतः सोमस्य जीवने वैराग्यम् उत्पन्नम्। तस्य बान्धवाः तं सूचितवन्तः यत् भवान् विवाहितः भवतु इति। अहं कश्चन सामान्यः वणिक् अस्मि। मया जीवने प्रगतिः एव न दृष्टा। एतादृशस्य मम विवाहः किमर्थम्? मरणपर्यन्तम् एवमेव कालं यापयिष्यामि। मम जीवने परिवर्तनमेव न आवश्यकम् इति दृढस्वरेण उक्तवान् सोमः। ललाटलिखितं यथा भवति तथा प्रचलति सर्वम् अपि। अस्माकम् इच्छानुगुणं किमपि न भवति। अतः एतस्मिन् वयसि भवतः वैराग्यं न युक्तम् इति तस्य बान्धवाः उक्तवन्तः। सोमः तेषां वचनम् अनङ्गीकुर्वन्, भाग्ये विश्वासं कुर्वन्तः भवन्तः मह्यं किमर्थं सूचनां यच्छन्ति? मम ललाटे यथा लिखितम् अस्ति तथा भविष्यति इति उक्तवान्। एकदा तं ग्रामं प्रति ब्रह्मानन्दः नाम कश्चन सन्यासी आगतवान्। सः जनान् उद्दिश्य भूतभविष्यद्वर्तमानविषयान् उक्त्वा सर्वेषाम् आत्मीयः जातः। सर्वे जनाः सोमं सन्यासिनः समीपं गच्छतु इति उक्तवन्तः चेदपि सोमः न गतवान्। अनन्तरं ब्रह्मानन्दः एव कदाचित् सोमं द्रष्टुम् आगतवान्। सोमः आगतवन्तं सन्यासिनं ब्रह्मानन्दं यथोचितं सत्कृतवान्। सन्तुष्टः सन्यासी उक्तवान्, भोः, जीवनं भगवता अस्मभ्यं दत्तः वरः। मनुष्यः आजीवनम् उत्साही न भवेत् इति। कार्यं, भोजनं, निद्रा इति एतावन्मात्रम् एव खलु जीवनं नाम। एतादृशात् जीवनात् अहं जुगुप्सितः अस्मि। अतः उत्साहेन भवितुं मया न शक्यते इति उक्तवान् सोमः। उत्साहेन भवितुं भवता जीवने किम् अपेक्ष्यते इति सोमं कुतूहलेन पृष्टवान् सन्यासी। अस्मिन् क्षणे एव मम सम्पत्तिः 10,00,000 भवेत्। मम पत्नी रूपवती, साम्राज्ञी च भवेत्। प्रतिदिनं सर्वे मां श्लाघेरन्। तदा एव मम जीवनम् आनन्ददायकं भविष्यति इति उक्तवान् सोमः। तदा ब्रह्मानन्दः हसन्, एकैकः अपि स्वजीवने राजा एव। तस्य पत्नी एव साम्राज्ञी भवति। सर्वेषाम् अपि जीवनस्य मूल्यं 10,00,000 अधिकम् एव। अतः जीवनं धनेन मातुं न शक्यते। अन्यजनाः अस्मान् यावत् न निन्दन्ति तावत् अस्माकं जीवने प्रतिक्षणं श्लाघनं प्राप्तम् इत्येव अर्थः। सर्वम् अस्माकं चिन्तनानुगुणं भविष्यति। सुखम् अस्ति इति वयं चिन्तयामः चेत् अस्ति, नो चेत् नास्ति इति उक्तवान्। स्वामिन्, एतादृशानि वेदान्तवचनानि मादृशाः अल्पाः ज्ञातुं न शक्नुवन्ति। अतः मम इच्छापूरणार्थं कोऽपि उपायः अस्ति चेत् वदतु, तदनुगुणं करोमि। नो चेत् एवमेव मां जीवितुं त्यजतु इति उक्तवान् सोमः दृढतया। तर्हि भवान् स्वस्य इच्छानुसारं सुन्दरीं युवतीं परिणयतु। अनन्तरं भवतः सम्पत्तिः 10,00,000 भविष्यति। भवतः पत्नी राज्ञी भविष्यति। सर्वे जनाः स्वयं भवतः समीपम् आगत्य श्लाघिष्यन्ते। समीचीनं खलु इति उक्तवान् सन्यासी। एतत् श्रुतवतः सोमस्य नेत्रे सन्तोषेण विशाले जाते। तथापि सोमः संशयेन, स्वामिन्,
एतत् वचनं मां तोषयितुम् एव भवता उक्तं न स्यात् खलु इति पृष्टवान् सोमः। ब्रह्मानन्दः आश्वासनं यच्छन् इव हस्तम् उन्मीय उक्तवान्, मया उक्तं सर्वं सत्यमेव भविष्यति, किन्तु भवतः जीवनं यथा पूर्वम् एव प्रचलिष्यति, परिवर्तनं तु न दृश्यते। उत्साहः धनेन सुखेन श्लाघनेन वा न प्राप्यते, सः मनसि भवेत्। तन्निमित्तं मनसः संस्कारः आवश्यकः इति। एतैः वचनैः सोमः प्रभावितः अभवत्। अतः सः रूपवतीं शारदाम् ऊढवान्। शारदा न केवलं बुद्धिमती, कार्यकुशलिनी च। सा उत्तमरीत्या पत्युः सेवां करोति स्म। तया यत्किमपि कार्यं क्रियते स्म चेदपि तेन सोमस्य वर्धनम् एव भवति स्म। विवाहानन्तरवर्षे एव तयोः एकः सुन्दरः पुत्रः अपि जातः। सोमः तं दृष्ट्वा आनन्दितः। पुत्रे अधिकं वात्सल्यं जातम्। मम पुत्रस्य जीवनं मज्जीवनसदृशं न भवेत् इति चिन्तयन् सोमः वाणिज्यम् इतोपि वर्धयितुं प्रयत्नं कृतवान्। तथापि तेन जीवने प्रत्यानुगुणा प्रगतिः न दृष्टा, यतः आयस्य अनुगुणं व्ययः अपि अधिकः जातः आसीत्। शारदा बहु सरला आसीत्। शाटिकाः आभरणानि च आवश्यकानि इति कदापि सा पतिं न पीडयति स्म। तदा तदा सा पतिं वदति स्म, अस्माकं भोजनार्थं कोऽपि क्लेशः नास्ति, आरोग्यम् उत्तमम् अस्ति, वासार्थं विशालं गृहम् अस्ति, एतस्मात् अन्यत् किम् आवश्यकम् अस्माकम् इति। शारदा विरामसमये सङ्गीताभ्यासं करोति स्म। सङ्गीताभ्यासेन शारदा श्रवणेन सोमः च शान्तिं लभेते स्म। शारदा बहु प्रतिभाशालिनी, अतः वर्षाभ्यन्तरे एव नगरे प्रवृत्तायां सङ्गीतस्पर्धायां सा प्रथमं पारितोषिकं प्राप्तवती। एवं सति कदाचित् तस्य ग्रामस्य परिसरे वज्रं प्राप्यते इति जनाः ज्ञातवन्तः। अनेके वज्रपरीक्षकाः वणिजः च विद्यानगरं प्रति आगतवन्तः। भूमेः उत्तममूल्यं प्राप्तम् इति कारणेन सोमस्य प्रतिवेशिनः सर्वे आगतेभ्यः वाणिज्ञेभ्यः स्वकीयं गृहं भूमिं च विक्रीय स्थलान्तरं गतवन्तः। वणिक् सोमः नूतनं स्थलं गत्वा वाणिज्यं कर्तुम् अशक्नुवन् ग्रामे एव स्थितवान्। अधुना सोमस्य प्रतिवेशिनः सर्वे धनशय्यायाम् एव निद्रान्ति स्म। सोमेन एकवर्षावधौ यावत् सम्पाद्यते स्म तावत् धनं ते धनिकाः एकदिनस्य विलासार्थं व्ययीकुर्वन्ति स्म। प्रायः ते सर्वे दुर्व्यसनिनः आसन्। तेषां मध्ये सोमः एकः एव उत्तमः आसीत्। अतः सोमस्य कष्टमेव आसीत्। महाधनिकानां मध्ये एषः एकः एव दरिद्रः इव आसीत्। वस्तुतः सोमः तु दरिद्रः न, किन्तु परितः विद्यमानजनानां सम्पत्तिः एतं तथा चिन्तयितुं प्रेरितवती आसीत्। सन्यासी माम् असत्यम् एव उक्तवान् अस्ति। विवाहितस्य मम 4 वर्षाणि अतीतानि, तथापि मम सम्पत्तिः न प्रवृद्धा। मम पत्नी अपि साम्राज्ञी न अभवत्। मया श्लाघनमपि न प्राप्तम् इति विलपन् आसीत् सोमः। एवं सति एकस्मिन् दिने विद्यानगरम् आगतः ब्रह्मानन्दः सोमं द्रष्टुं गतवान्। तस्मिन् समये सोमः पुत्रेण सह क्रीडन् आसीत्। सन्यासी तं दृष्ट्वा, अहो, सम्प्रति भवतः मुखे महान् उत्साहः दृश्यते।
भवान् विवाहितः इति कारणेन भवतः जीवने महत् परिवर्तनमेव जातम् अस्ति इति उक्तवान्। सोमः पुत्रम् अन्तः प्रेषयित्वा सन्यासिनं नमस्कृत्य उक्तवान्, स्वामिन्, अधुना मम जीवने विरक्तिः नास्ति, तथापि भवता यथा उक्तं तथा परिवर्तनं किमपि न दृष्टं मया इति। तदा सन्यासी हसन् उक्तवान्, भवतः जीवने मया उक्तं परिवर्तनं सर्वं जातमस्ति एव, किन्तु मया उक्तम् आसीत् खलु जीवनं यथा पूर्वं प्रचलिष्यति इति, तथैव प्रचलत् अस्ति इति। तच्छ्रुत्वा सोमः आश्चर्येण, स्वामिन्, मम जीवनं यथा पूर्वमेव अस्ति इति तु सत्यमेव, परन्तु भवता उक्तं परिवर्तनं किमपि मया न दृष्टम्। भवता उच्यते यत् परिवर्तनं जातम् अस्ति इति, तत् कथं जातमस्ति, कृपया विवृणोतु इति उक्तवान्। तावता पार्श्वगृहतः एका वृद्धा आगत्य सोमम् उक्तवती, अयि भोः, भवादृशं पुत्रं प्राप्तवन्तौ भवतः मातापितरौ एव नितरां भाग्यशालिनौ। मम त्रयः पुत्राः सन्ति, ते सर्वे अपि मद्यपाः, अतः मम गृहे शान्तिः एव नास्ति। अहं किञ्चित्कालं यावत् भवतः गृहे उपविश्य रामायणं पठित्वा गच्छामि। अत्र भवतः आक्षेपः नास्ति खलु इति। सोमः शिरश्चालनेन अङ्गीकारं सूचितवान्। सा वृद्धा गृहस्य अन्तः गतवती। सन्यासी मन्दं हसन् उक्तवान्, भवतः प्रतिवेशिनां दुर्व्यसनकारणात् प्रतिदिनं यः कोऽपि भवन्तं श्लाघते एव खलु इति। सोमः आश्चर्यचकितः सन् सत्यम् इति अङ्गीकृतवान्। तावती काले सोमस्य पत्नी आगत्य सन्यासिने क्षीरं दत्तवती। सन्यासी क्षीरचषकं स्वीकुर्वन्, अम्ब, केभ्यश्चित् दिनेभ्यः पूर्वं भवती सङ्गीतस्पर्धायां पारितोषिकं प्राप्तवती खलु, तत्र भवत्यै दत्ता प्रशस्तिः का इति पृष्टवान्। सा लज्जया शिरः अवनमय्य उक्तवती, सङ्गीतसाम्राज्ञी इति। श्रुतवान् खलु भवान्, भवतः पत्नी साम्राज्ञी अस्ति इति उक्तवान् सन्यासी। असन्तृप्त्या शिरः चालयन् पृष्टवान् सोमः, तर्हि मम सम्पत्तिः 10,00,000 रूप्यकात्मिका कुतः न अभवत् इति। गृहं भूमिः च विक्रीयते चेत् कियत् धनं प्राप्येत इति किम् अन्यान् विचारितवान् भवान् इति पृष्टवान् सन्यासी। सोमः दिग्भ्रान्तः सन् उक्तवान्, आम्, ततः 10,00,000 रूप्यकपरिमितं धनं, ततोपि अधिकं वा प्राप्येत, किन्तु एतत् सर्वं विक्रीय अहं कुत्र गच्छानि? एतत् मम जन्मस्थलम्, अत्रैव अहं प्रवृद्धः, एतत् मम परिचितस्थलम् अपि इति। भवतः भाग्यम् अस्ति, अतः जीवने भवता यानि परिवर्तनानि इष्टानि तानि सर्वाणि प्राप्तानि, किन्तु भवतः जीवनं यथा पूर्वमस्ति। एतस्य कारणं भवतः चिन्तनक्रमे स्थितः दोषः। ग्राममपि अत्यजन् क्रियमाणं वाणिज्यमपि अपरिवर्तयन् भवान् परिवर्तनम् अपेक्षते चेत् जीवनं कथं परिवर्तनं भवेत्? भवतः जीवने अपेक्षितं परिवर्तनम् आवश्यकं चेत् भवान् स्वचिन्तने परिवर्तनम् आनयेत्, सत्यं ननु इति उक्तवान् ब्रह्मानन्दः। एतत् श्रुतवतः सोमस्य ज्ञाननेत्रे उद्घाटिते। सः सन्यासिनं नमस्कृत्य उक्तवान्, स्वामिन्, मम जीवनं बहु उत्तमम् अस्ति। एतद् भाग्यम् अज्ञात्वा मया परिवर्तनम् इष्टम्। एषः मम एव दोषः। अहम् अत्रैव वासं करिष्यामि, एवमेव जीविष्यामि। इतः परं मम जीवने निरुत्साहः एव न भविष्यति इति। सन्यासी तृप्त्या शिरः चालयन् ततः प्रस्थितवान्।
कथा समाप्ता।